गोपिका जीवन स्मरणम गोविंदा गोविंदा। एकोन शततमं दशकम् तुन्नुट्रु उन्पदावदु दशकत्तिले भगवानुडय वेद स्वरूपत्त वर्णिकरार। विष्णोर वीर्याणि कोवा कथयतु धरणेः कच्छरेणोन्मिमीते यस्यैवाङ्घ्रित्रयेण त्रिजगदभिमितं मोदते पूर्णसंप योऽसौ विश्वानि धत्ते प्रियमिह परमं धाम तस्याभियायां तद्भक्ता यत्र माद्यन्ति अमृतरसमरन्दस्य यत्र प्रवाहः। आद्यायाशेषकर्त्रे प्रतिनिमिषनवीनाय भर्त्रे विभूतेः भक्तात्मा विष्णवे यः प्रदिशति हविरादीनि यज्ञार्चनादौ कृष्णाद्यं जन्मयो वा महदिह महतो वर्णयेत् सोऽयमेव प्रीतपूर्णो यशोभिः त्वरितम् अभिसरेत् प्राप्यमन्ते पदं ते। हे स्तोतारः कवीन्द्राः तमिह खलु यथा चेतयद्वे तथैव व्यक्तं वेदस्य सारम् प्रणुवत जननोपात्तलीलाकथाभिः। जानन्तश्चास्य नामानि अखिल सुखकराणि इति संकीर्तयध्वं हे विष्णो कीर्तनाद्यैः तव खलु महतः तत्त्वबोधं भजेयम्। विष्णो कर्माणि संपश्यत मनसि सदा यैस धर्मानबन्धात् यानीन्द्रस्यैष भृत्यः प्रियसखैव च व्यातनोर्क्षेमकारी। ईक्षन्ते योगसिद्धाः परपदम् अनिशं यस्य सम्यक् प्रकाशं विप्रेन्द्रा जागरूकाः कृतबहुनुतयो यच्च निर्भासयन्ते। नो जातो जायमानोऽपि च समधिगतः त्वन्महिम्नोऽवसानं देवश्रेयांसि विद्वान् प्रतिमुहुरपि ते नाम शंसामि विष्णो तं त्वां संस्तौमि नानाविधनुति वचनैः अस्य लोकत्रयस्य त्वं विभ्राजमाने विरचितवसतिं तत्र वैकुण्ठलोके। आपसृष्ट्यादिजन्याः प्रथममयि विभो गर्भदेशे धदुस्त्वां यत्र त्वय्येव जीवा जलशयनहरे संगता ऐक्यमापन् तस्याजस्य प्रबोते विनिहितमभवत् पद्ममेकं हि नाभौ दिक्पत्रं यत्किलागुः कनकधरणिभृत् कर्णिकं लोकरूपं। हे लोका विष्णुरेतत् भुवनम् अजनयत् तन्न जानीत यूयम् युष्माकं ह्यन्तरस्थं किमपि तदपरं विद्यते विष्णुरूपं। निहारप्रज्ञमाया परिवृतमनसो मोहितानामरूपैः प्राणप्रीत्यैकतृप्ताः चरतमकपरा हन्तनेच्छा मुकुन्दे। मूर्द्रामक्ष्णां पदानां वगसि खलु सहस्राणि सम्पूर्य विश्वं तत्प्रोत्क्रम्यापि तिष्ठन् परिमितविवरे
भासी चित्तांतरेपि भूतं भव्यं च सर्वं परपुरुष भवान् किंच देहेन्द्रियादिषु आविष्टो ह्युद्गतत्वात् अमृतसुकरसं चानुबुङ्क्षे त्वमेव यत्तु त्रैलोक्यरूपं दददपि च ततो निर्गतानन्तशुद्ध ज्ञानात्मा वर्तसे त्वं तव खलु महिमा सोऽपि तावान् किमन्यत् स्तोकस्ते भाग एवा किल भुवनतया दृश्यते त्र्यंशकल्पं भूयिष्ठं सान्द्रमोदात्मकम् उपरि ततो भाति तस्मै नमस्ते अव्यक्तं ते स्वरूपं दुरधिकमतमं तत्तु शुद्धैकसत्त्वं व्यक्तं चाप्येतदेव स्फुटम् अमृतरसाम्बोधि कल्लोलतुल्यं सर्वोत्कृष्टामभीष्टां तदिह गुणरसेनैव चित्तं हरन्ति मूर्तिं ते संश्रयेहं पवनपुरपते पाहि मां कृष्णरोगात् श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्दा गोविन्दा